लोकसभा निर्वाचनार्थं प्रचारपरम् अभियानं चरमस्तरे। प्रधानमंत्री नरेंद्र मोदी अद्य उत्तरप्रदेशस्य मेरठ जनपदात् निर्वाचनपरं शङ्खं ध्मायात्। अद्य प्रभृति राजस्थानस्य द्विदिवसीय निर्वाचनयात्रायां भवेत् भाजपादलीयः वरिष्ठनेता अमित शाहः। जयपुरे लोकसभा निर्वाचनार्थं केन्द्रीय समितेः उपवेशने भवेदसौ उपस्थितः। सीकर जनपदे भवेत् तदीयः मार्गीया जनसभा। नवदिल्ल्याः रामलीला मैदान इत्यत्र अद्य विपक्षिदलानाम् इण्डी इत्याख्यायाः महासंयुतेः लोकतन्त्ररक्षणाय आयोज्यते मार्गीया जनसभा। महासंयुतेः अनेके प्रमुखनेतारः अत्र भवेयुः सम्मिलिताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य भाजपा इत्येतस्य दलस्य वरिष्ठनेतारं पूर्वोपप्रधानमन्त्रिणं लालकृष्ण अडवाणी इत्येतं भारतरत्नालङ्करणेन सम्मानयेत्। रोहन बोपन्ना मैथ्यू एब्डेन इत्येतयोः युगलेन मियामी ओपन इत्येतस्याः प्रतियोगितायाः पुरुषयुगलोपाधेः विजितः। अन्तिमे निर्णायके च संघट्टे क्रोएशिया देशस्य इवान डोडिग संयुक्त राज्य अमेरिका देशस्य ऑस्टिन क्राजिसेक इत्येतयोः युगलं पराजितं जातम्। पूर्वोत्तर भारते ऋतुगत वातावरण स्वरूपं परिवर्तितुमर्हम्। ऋतु विज्ञान विभागेन सोमवासरं यावत् प्रचंड वृष्टेः झंझावातस्य च प्रबला संभावना अस्ति अभिव्यक्ता। अभिवादे अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी नमो ऐप इति अनुप्रयोगमाध्यमेन केरलराज्यस्य भाजपादलीय कार्यकर्तृभिः समं संवादं साधितवान्। अत्र संवादे प्रधानमंत्री आगामि लोकसभा निर्वाचनम् आलक्ष्य दलीय कार्यकर्तॄणाम् उत्साहं संवर्धितवान् ततः निर्वाचनपरान् परामर्शान् च गृहीतवान्। प्रधानमन्त्रिणा अत्र उक्तं यत् राज्ये एलडीएफ यूडीएफ इत्येतयोः दलयोः भ्रष्टाचारविषये तावत् जनता जागरणीया इति। राष्ट्रपति भवने ह्यः भारतरत्न पुरस्कार समारोहः भव्यतया आयोजितं गतः। राष्ट्रपतिपदासीना द्रौपदी मुर्मु वर्या देशस्य सर्वोच्च नागरिक सम्मानेन चतुःसंख्याकान् विशिष्टान् जनान् सम्मानितवती। तेषु चतुर्षु जनेषु पूर्व प्रधानमन्त्री पीवी नरसिंहरावः मरणात् परं भारतरत्नेन सम्मानितः। सम्मानं च एतं तदीयपुत्रः पीवी प्रभाकररावः गृहीतवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या पूर्व प्रधानमन्त्रिणं चौधरी चरण सिंहमपि मरणात् परं भारतरत्नालङ्करणेन सम्मानितवती। सम्माननं हि एतत् चौधरी चरण सिंहस्य पौत्रः जयन्त सिंहः गृहीतवान्। एतेन सह एव राष्ट्रपतिः बिहारस्य पूर्वमुख्यमन्त्रिणं कर्पूरी ठाकुरम् अपि मृत्योः परं भारतरत्न पुरस्कारेण व्यभूषयत्। एष च विशेषसम्मानः तदीयपुत्रेण रामनाथ ठाकुरेण गृहीतः। राष्ट्रपतिः तावत् डॉक्टर एम.एस. स्वामिनाथन् इत्येतमपि मरणात् पश्चादेव भारतरत्नरूपेण विशिष्टसम्मानेन अलङ्कृतवती। एतं च सम्मानविशेषम् एम.एस. स्वामिनाथन् इत्यस्य पुत्री नित्यारावः गृहीतवती। भारतीय जनता पार्टी इत्येतेन दलेन लोकसभा निर्वाचनम् अभिलक्ष्य ह्यः ओडिशा पंजाब पश्चिम बंगाल राज्यानां प्रत्याशिनां नाम अष्टमी सूची प्रवर्तिता। इतः सूच्यां दलेन 11 संख्याकानां प्रत्याशिनां नामानि समुद्घुष्टानि। यत्र कटक लोकसभासनात् भर्तृहरि महताबः, लुधियाना लोकसभासनात् रवनीत सिंह बिट्टू इत्यसौ अथ पटियाला लोकसभासनात् परनीत कौर इत्यसौ च प्रत्याशिषु विशिष्टाः। भारतीय जनता पार्टी इत्येतेन दलेन निर्वाचनपरायाः घोषणापत्रसमितेः उद्घोषणा कृता अस्ति। एतस्यां हि समित्यां 27 संख्याकाः सदस्याः सन्ति, येषां नेतृत्वं केन्द्रीयमन्त्री राजनाथ सिंहः निभालयति। निर्मला सीतारामन्वर्या समितिसंयोजकपदं बिभर्ति। पीयूषगोयलः च सह संयोजकपदवीं धत्ते। ध्यातव्यम् एतत् यत् भाजपा इत्येतस्य दलस्य राष्ट्रीय अध्यक्षः जेपी नड्डा इत्यसौ निर्वाचनघोषणापत्रसमितेः उद्घोषणं विहितवान् इति।
आयकर विभागस्य अधिसूचनां समाश्रित्य कांग्रेसदलेन राजनीतिरीतिः तीव्रीक्रियते। कांग्रेसदलपक्षतः उक्तं गतमस्ति यत् पुनः अधिसूचनाः दीयमानाः सन्ति इति धिक् कांग्रेसदलीयः नेता जयराम रमेशः वार्ताहरसम्मेलने एवं आरोपान् प्रकाशितवान्। बार बार कल रात को भी 2 और नोटिस मिले हमें। कल जब हम प्रेस कॉन्फ्रेंस कर रहे थे तब तक 4 नोटिस हमें मिले थे। कल रात को 2 और नोटिस मिले हैं और आज मैं नहीं जानता हूं और कितने नोटिस आएंगे, क्योंकि अभी तक केसरी जी के जमाने तक ही नोटिस आए हैं। उनके पहले भी कई कोषाध्यक्ष थे। आयकर विभागस्य अधिसूचनाः समाश्रित्य कांग्रेसदलीयां कुत्सितां राजनीतिम् आलक्ष्य केन्द्रीयमन्त्री अनुराग सिंह ठाकुरः अवदत् यत् कांग्रेसदलं विधेः दृष्ट्याम् अपराधेन अन्वितम् अस्ति, अतः तद्विरुद्धं विधिसम्मतमेव कार्यजातम् अनुष्ठीयमानमस्ति इति। मुझे राहुल गांधी जी पर हंसी आ रही है कि जिनकी पार्टी 60 साल सत्ता में रही, आज वो नियमों की कानून की धज्जियां उड़ा रहे हैं। राहुल गांधी जी की पार्टी क्या इनकम टैक्स रिटर्न फाइल नहीं करेगी? क्या वो कानून से ऊपर है? जब उनको नोटिस दिया जाए तो क्या उसमें नहीं आएंगे? और जब वो कोर्ट गए, एपीलेट ट्रिब्यूनल गए, सब जगह कांग्रेस पार्टी हारी है, सब जगह हारी है, इसलिए उनको डिमांड नोटिस निकला है। कानून की आंखों में कांग्रेस अपराधी है, कांग्रेस ने नियमों का पालन नहीं किया है, इसीलिए उनको कोई राहत भी नहीं मिली। लोकसभा निर्वाचनस्य द्वितीयचरणाय नामाङ्कनपरा प्रक्रिया तीव्रतरा जाता अस्ति। ह्यः केरलस्य तिरुवनन्तपुरम् इत्यस्य अट्टिङ्गल लोकसभा निर्वाचनक्षेत्रात् केन्द्रीयमन्त्री अथ भाजपादलीयः नेता वी मुरलीधरन् इत्यसौ नामाङ्कनपत्रं प्रपूरितवान्। केन्द्रीय मंत्री भाजपादलीय नेता गजेन्द्र सिंह शेखावतः जोधपुर संसदीय निर्वाचन क्षेत्रात् नामाङ्कनपत्रं प्रपूरितवान्। शेखावतः अनारतं तृतीयवारं जोधपुरासनात् प्रत्याशित्वेन दलपक्षतः उद्घुष्टः अस्ति। तावत् नामाङ्कनपत्र प्रपूरणात् पूर्वं नामाङ्कनक्रमे तत्पृष्ठे आगतं जनसमूहम् असौ सम्बोधितवान्। एतस्मिन् विशिष्टे हि जनसमूहे राजस्थानस्य मुख्यमन्त्रिणं भजनलाल शर्माणं समेत्य जोधपुर क्षेत्रस्य सर्वे एव विधायकाः उपस्थिताः आसन्। केन्द्रीय मंत्री भाजपादलीयः च प्रत्याशी राजीव चन्द्रशेखरः तिरुवनन्तपुरम् इत्यतः स्वनामाङ्कनपत्रं प्रपूरितवान्। लोकसभा निर्वाचनसङ्गरे तु चन्द्रशेखरस्य सामुख्यं ततः अनारतं त्रिवारं जयम् अवाप्यमानेन सांसदेन शशि थरूर इत्येतेन सह भविष्यति। केरलराज्ये आहत्य 20 आसनानि सन्ति। एतस्मिन् च क्रमे भाजपा इत्येतत् दलम् अत्र पूर्णतः सन्नद्धतया सह निर्वाचनक्षेत्रे प्रविशति। भाजपादलं तावत् विश्वसिति यत् राज्यात् अप्रत्याशितफलं प्राप्तं भवेत् इति। कांग्रेसदलेन लोकसभा निर्वाचनेभ्यः कर्णाटकस्य कोलारासनात् प्रत्याशिनः नामोद्घोषणा कृता। केवी गौतमः एतस्मात् आसनात् कांग्रेसदलस्य प्रत्याशी भविष्यति। यद्यपि एतस्मात् आसनात् राज्यस्य खाद्य नागरिकापूर्तिमन्त्रिणः के.एच. मुनियप्पा इत्यस्य जामातुः चिक्का पेदन्ना इत्येतस्य नैर्वाचनिकसमरे कांग्रेसदलस्य प्रत्याशिरूपेण सहभागः आशङ्क्यते स्म। परं परिवारवादम् आलक्ष्य कांग्रेसदले विरोधः सञ्जातः। कार्यकर्तॄणां विरोधप्रदर्शनेन मुनियप्पा इत्यस्य जामातुः नाम एव तावत् साम्प्रतं सूचितः बहिर्भूतमस्ति। इंडी संयुतेः अंतर्गतं बिहारस्य आरा, काराकाट, नालन्दासनेभ्यः झारखण्डस्य कोडरमा, अगियाव् विधानसभोपनिर्वाचन क्षेत्रेभ्यः माले इति दलेन स्वप्रत्याशिनां नामोद्घोषणा कृता। पटनानगरे आयोजिते एकस्मिन् वार्ताहरसम्मेलने माले इति दलस्य राज्यसचिवेन कुणालेन, विधानपार्षदेन शशि यादवेन, वरिष्ठनेत्रा के.डी. यादवेन, विधायकेन गोपाल रविदासेन च संयुक्तरूपेण एषा घोषणा कृता। ध्येयास्पदम् एतत् यत् भाकपा माले इत्येतेन दलेन एतस्मिन् वर्षे लोकसभा निर्वाचनेभ्यः आरातः सुदाम प्रसादः, काराकाटतः राजारामसिंहः, नालन्दातः सन्दीप सौरभः, झारखण्डस्य कोडरमासनात् विनोद सिंहः अथ च अगियाव् विधानसभायाः उपनिर्वाचनेभ्यः शिवप्रकाशरञ्जनः प्रत्याशिरूपेण चिताः। मालेति दलस्य नेतृभिः उक्तं यत् बिहारस्य सर्वेभ्यः 40 आसनेभ्यः सम्पूर्णैकतया जयस्य सङ्कल्पेन च एन्डी संयुतिः प्रयासं करिष्यति। दलेन एप्रिल मासस्य 3 दिनाङ्के पटनानगरस्य गेट् पब्लिक् लाइब्रेरी इत्येतस्मिन् स्थले कार्यकर्तॄणां सम्मेलनमपि आयोजयिष्यते।
पूर्वलोकसभाध्यक्षस्य कांग्रेसदलस्य च शीर्षस्तरीयनेतुः शिवराज पाटिलस्य पुत्रवधूः डॉक्टर अर्चना पाटिल चाकूरकरः भाजपादलस्य सदस्यतां स्वीकृतवती। ध्येयास्पदमेतत् यत् डॉक्टर अर्चना पाटिल चाकूरकरः लातूरजनपदे अतीव लोकप्रिया अस्ति। लातूरजनपदे भाजपादलस्य शक्तिः एतेन वर्धिष्यते। अत्रावसरे महाराष्ट्रस्य उपमुख्यमन्त्रिणा देवेन्द्र फडणवीस इत्येतेन उक्तं यत् प्रधानमन्त्रिणा नरेन्द्रमोदिनः विकासकार्येभ्यः मूल्येभ्यः च प्रेरणां प्राप्य डॉक्टर अर्चना भाजपादले सम्मिलिता अभवत्। एतस्मिन्नेव क्रमे डॉक्टर अर्चना पाटिल चाकूरकरः उक्तवती यत् मोदी प्रशासनेन महिलाभ्यः महत्त्वपूर्णपदक्षेपाः अनुष्ठिताः, यतः प्रेरणां प्राप्य सा भाजपादलस्य सदस्यतां स्वीकरोति इति। डॉक्टर तेजस्विनी गौड़ा इत्यसौ 4,200 9,200 यावत् कर्णाटके सांसदपदानुगुणं दायित्वम् अनुष्ठितवती। सा एव डॉक्टर तेजस्विनी गौड़ा कांग्रेसनेतुः जयराम रमेशस्य पवन खेरा इत्यस्य च उपस्थित्यां कांग्रेसदलीयां सदस्यतां स्वीकृतवती। देशस्य समभूमिराज्येषु शनैः तापमानाङ्कनं यद्यपि वर्धते, परं पर्वतीयराज्येषु साम्प्रतमपि हिमपातस्थितिः आपतिता अस्ति। हिमाचलप्रदेशस्य लाहौल स्फीति स्थले रोहताङ्गस्थलस्य अटल टनल इति सुरङ्गक्षेत्रे च हिमपातः सञ्जातः, येन तापमाने तत्र अपचितिः जाता। केन्द्रीय मंत्रालयाधीना भारतीय भाषा समितिः असमस्थ गुवाहाटी विश्वविद्यालयीय संस्कृत विभागः इत्येतयोः सहयोगेन मार्च मासस्य 22तमे दिनाङ्के गुवाहाटी विश्वविद्यालयीय संस्कृत विभागे अपि च मासस्य एतस्य 28 दिनाङ्के गुवाहाटी स्थित कृष्णकान्त संदिकै सर्वकारीय संस्कृत महाविद्यालयीय प्रेक्षागृहे जगद्गुरु शंकराचार्य व्याख्यानमाला इति विषयान्तर्गतं व्याख्यानद्वयम् आयोजितम् अभवत्। प्रथमव्याख्यानसत्रस्य मुख्यवक्तृरूपेण प्राच्यविद्यानिष्णातः राष्ट्रपति पुरस्कारभाक् डॉक्टर राजेन्द्रनाथ शर्मा वर्यः शंकराचार्यस्य रचनावली तद्गतं भारतीयम् ऐक्यम् इति शीर्षकम् आश्रित्य भाषणं प्रस्तुतवान्। तेन उक्तं यत् शंकराचार्य प्रतिपादितानां ग्रन्थानां पाठेन तद्गतम् आदर्शम् अनुसृत्य च भारतवर्षे किं वा अखिले एव विश्वे ऐक्यस्थापनं नूनं सुकरं भविष्यति। शंकराचार्य लिखिते ग्रन्थे जीवब्रह्मणोः ऐक्यविषयकं वर्णनं कथमिव इत्येतत् सर्वमेव एतस्मिन् व्याख्याने सुश्रुतया निरूपितं जातम्। द्वितीय व्याख्यानसत्रस्य मुख्यवक्तृपदम् अलङ्कृतवान् चिन्मय मिशन इति प्रतिष्ठानस्य आचार्यः स्वामी मित्रानन्दवर्यः, येन आचार्य शंकर प्रतिपादितग्रन्थानां प्रासङ्गिकता इति शीर्षकम् आश्रित्य बहु सम्यक्तया स्वकं वक्तव्यम् उपस्थापितम्। तदनुसारेण केषां ग्रन्थानां पाठेन शंकराचार्य प्रतिपादितम् अद्वैतवादगत निगूढतत्त्वं ज्ञायते इत्येतत् सर्वं वर्तमानकालिकैक युवजनैः किं करणीयम् इत्यादि विषयोपस्थापनेन समुपस्थिताः जनाः आकृष्टाः दृष्टाः। एतस्य कार्यक्रमस्य स्थानीय समन्वयकत्वं निभालयन्ती गुवाहाटी विश्वविद्यालयीय संस्कृत विभागाध्यक्षा आचार्या सुदेशना भट्टाचार्यवर्या भारतीय भाषा समितिं प्रति कृतज्ञतावचनानि व्याहृत्य एतादृशैः अनुष्ठानैः युवसमाजे शंकराचार्य प्रतिपादित मानवचरित्रोन्नयनरूपादिकं तत्त्वजातं विस्तृतिं गमिष्यति इति निरूपितवती। प्रिय वीक्षकाः, स्मारणार्थमेतत् भवद्भ्यः यत् संस्कृत साप्ताहिक कार्यक्रमस्य वार्तावली इत्येतस्य पुनः प्रसारणम् अद्य प्रातः एव 7:30 जायेत इति। अयोध्यायाम् आयोजिता जाता अद्वितीया अखिल भारतीया शास्त्रीय स्पर्धा। वेद तो विज्ञान के अर्थ नहीं है, और वेदों की तो शुरुआत ही विज्ञान से होती है। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।